नमस्ते स्वागतमत्र भवतां वार्ता संस्कृते कार्यक्रमे अस्मिन् इयमत्र रेश्मा अथो प्रमुखवार्ताः। रूप दुनिया के सामने पाकिस्तान का प्रकट हो रहा था। इन सब से दुनिया का ध्यान हटाने के लिए पाकिस्तान ने हमारे देश की पश्चिमी सीमाओं पर प्रधानमंत्री श्री नरेंद्र मोदी वर्यः पाकिस्तानोपरि कठोरभाषाया विमर्शनम् अकरोत्। पाकिस्तानस्य कुरूपः विश्वराष्ट्राणि सन्दृष्टानि। सीमाप्रदेशे पाकिस्तानः भारतसैनिकानां विराटस्वरूपः सन्दृष्टः इति प्रधानमन्त्री अकथयत्। राजस्थानस्य जैसाल्मेर् इत्यस्मिन् स्थाने प्रधानमन्त्री श्री नरेंद्र मोदी वर्यः अकथयत्। महाराष्ट्रराज्ये प्रवृत्तवाहनापघाते 5 कैरलिकाः मृताः अभवन्। पुणे समीपस्य सत्तारा इत्यस्मिन् स्थाने अपघातः प्रवृत्तः। अपघाते अस्मिन् 7 जनाः परीक्षिताः अभवन्। कोडियेरी बालकृष्णस्य स्थानत्यागः दले प्रतिसन्धिं जनयति। कोडियेरी बालकृष्णमिव मुख्यमन्त्री पिणराई विजयोऽपि स्थानत्यागं करणीयमिति विपक्षदलानि अभिप्रयन्ति। कोडियेरी बालकृष्णाय अवष्टम्भः कृत्वा अधिकाधिकनेतारः समागतवन्तः। विश्वचषक योग्यता प्रतियोगितायां ब्रजीलराष्ट्राय तृतीय विजयम् अवाप्तम्। वेनेजुएलां विरुध्य प्रवृत्तप्रतियोगितायां ब्रजीलराष्ट्राय विजयं प्राप्तम्। ब्रजीलगणाय रोबर्टो फिर्मिनो सिग्ममेकं सम्पादितवान्। वार्ताः विस्तरेण। प्रधानमन्त्री श्री नरेंद्र मोदी वर्यः पाकिस्तानोपरि कठोरभाषया विमर्शनम् अकरोत्। पाकिस्तानस्य कुरूपः विश्वराष्ट्राणि सन्दृष्टानि। सीमाप्रदेशे पाकिस्तानः भारतसैनिकानां विराटस्वरूपः सन्दृष्टः इति प्रधानमन्त्री अकथयत्। राजस्थानस्य जैसाल्मेर् इत्यस्मिन् स्थाने प्रधानमन्त्री श्री नरेंद्र मोदी वर्यः अकथयत्। भारतसैनिकाः सीमावर्ती प्रदेशान् सुदृढप्रकारेण रक्षणं कुर्वन्ति इति निश्चयेन एव भारतं सुशक्तप्रक्रमाः स्वीकुर्वन्ति। सम्प्रति सीमाप्रदेशानां वृद्ध्यर्थं केचन राष्ट्राणि यत्नमाचरन्ति इत्यनेन विश्वशान्तौ प्रतिसन्धिं सञ्जातम्। सीमावर्ती स्थानेषु भारतसैनिकानां वीरता पाकिस्तान राष्ट्रेण सन्दृष्टम्। पाकिस्तान राष्ट्रेण आचरित अतिक्रमणाय भारतेन शक्तप्रतिक्रिया प्रदत्ता इति नरेंद्र मोदी वर्यः अकथयत्। जब पाकिस्तान की सेना बांग्लादेश के निर्दोष नागरिकों पर अत्याचार कर रही थी, जुल्म कर रही थी, नरसंहार कर रही थी, बहन बेटियों पर अमानवीय जुल्म हो रहे थे और पाकिस्तान की सेना के लोग कर रहे थे। इन हरकतों से पाकिस्तान का घृणित चेहरा उजागर हो रहा था। भयंकर रूप दुनिया के सामने पाकिस्तान का प्रकट हो रहा था। इन सब से दुनिया का ध्यान हटाने के लिए पाकिस्तान ने हमारे देश की पश्चिमी सीमाओं पर मोर्चा खोल दिया। लेकिन हमारे सैनिकों ने जो मुंह तोड़ जवाब दिया, पाकिस्तान को लेने के देने पड़ गए। किमपि समस्यान् अभिमुखीकर्तुं सुसज्जाः सन्ति भारतसैनिकाः। अस्माकं राष्ट्रस्य सम्पत्तिः वर्तन्ते सैनिकाः। परस्पराश्रय अवबोधनम् इति नीतिः भवति भारतस्य। परन्तु भारतोपरि अतिक्रममाचरति तर्हि प्रतिक्रिया प्रदास्यति। भारतस्य 30-1 कोटि जनाः सैनिकैः साकं विद्यन्ते। सर्वे भारतीयाः अपि सैनिकानां यत्ने स्वाभिमानतायां भवन्ति इत्यपि प्रधानमन्त्री अवदत्। वार्तादलं जनम्। जम्मूकश्मीरे भारतसैनिकैः दीपावलिपर्व समाचरणम् अकुर्वन्। लघुविस्फोटकवस्तूनां तथा इतरे वर्णवस्तूनां च ज्वालने भारत माता की जय इति उद्घोषणे च सैनिकाः दीपोत्सवः समाचरितवन्तः। प्रधानमन्त्री श्री नरेंद्र मोदी वर्यः सर्वेभ्यः नागरिकेभ्यः दीपावली आशंसां प्रदत्तवान्। संवत्सरस्य अस्य पर्वः आनन्दपूर्णं भूयात्, सर्वेषां स्वास्थ्यस्थितिः सुष्ठुः भवतु इति च नरेंद्र मोदी वर्यः ट्विट्टर् पुटे अलिखत्।
राममन्दिरस्य प्रारम्भणात् पश्चात् जायमान प्रथम दीपावली पर्वाचरणे विद्यन्ते अयोध्या नगरी। मुख्यमंत्री योगी आदित्यनाथः राज्यपाल आनंदीबेन पटेलः च ह्यः अयोध्यां समागत्य दीपावली पर्वाचरणम् अकुर्वन्। दीपावली दिने रामकीपेटी स्थाने सार्ध 5 लक्षाधिकं मृद्दीपानां प्रोज्वलनं प्रवृत्तम्। राममन्दिरस्य शिलान्यास कार्यक्रमात् पश्चात् विद्यमान दीपावली दिनाय सुस्वागतमाचरति अयोध्या। वक्त चाहिए ना मुझको आराम के लिए, मेरी जिंदगी है सिर्फ मेरे राम के लिए, मेरी जिंदगी है सिर्फ मेरे राम। दीपोत्सव समाचरणे भागं गृहीतुं रामजन्मभूमौ योगी आदित्यनाथः दर्शनं कृतवान्। तदनु रामकीपेटी स्थाने प्रवृत्ते सरयू आरती इति कार्यक्रमे अपि योगिना भागम् अपचन्। अयोध्यायां राममन्दिर निर्माणमारब्ध प्रधानमन्त्री नरेन्द्रमोदी वर्यं योगिना प्रशंसा प्रदत्ता। आविश्येषु विद्यमान भक्तानां प्रतीक्षायै विरामः सञ्जातः। आगामि संवत्सरेषु रामभक्तेभ्यः अयोध्यायां दीपावली पर्वं समाचरितुम् अवसरः भविष्यन्ति इति योगिना भणितम्। वक्त चाहिए ना मुझको आराम के लिए, मेरी जिंदगी है सिर्फ मेरे राम के लिए, मेरी जिंदगी है सिर्फ। वार्तादलं जनम्। जीवनकलायाः आचार्यः श्री श्री रविशङ्करवर्यः सर्वेभ्यः दीपावली आशंसां प्रदत्तवान्। कोरोना महामारी अधिगम्य शोभनस्य सम्पदस्य च कालः समागच्छन्ति इति रविशङ्करवर्यः आशंसां प्रकटितवान्। You very healthy, happy Diwali to everybody. Enjoy this festival of light and remember you are the pure consciousness which is immortal, is all pervading and full of knowledge and wisdom. UAE राष्ट्रस्य उपराष्ट्रपति एवं दुबाई शासनाधिकारी शेख मोहम्मद बिन राशिद अल मक्तूम वर्यः दीपावली पर्व समाचरणस्य आशंसां प्रदत्तवान्। UAE नागरिकेभ्यः अशेषे विश्वे दीपावली पर्वाचरणं कृतेभ्यः सर्वेभ्यः आशंसां प्रददाति इति अयं ट्विट्टर् मध्ये अलिखत्। भूतपूर्व प्रधानमंत्री पंडित जवाहरलाल नेहरू वर्यस्य जन्मवार्षिकदिवसे अस्मिन् प्रधानमंत्री नरेन्द्रमोदी वर्यः श्रद्धाञ्जलिः अर्पितवान्। भारतस्य प्रथम प्रधानमंत्री वर्याय श्रद्धाञ्जलिः अर्पयति इति प्रधानमंत्री ट्विट्टर् पुटे अलिखत्। वट्टोली स्थाने विद्यमान उच्चतम विद्यालये चित्रकाराणां नेतृत्वे चाचा नेहरोः चित्ररचनया प्रशिक्षणं प्रदत्तम्। शिशुदिनस्य भागतया भवति चित्ररचना कार्यक्रमः। 62 चित्रकाराः ऑनलाइन द्वारा चित्ररचनांशाः पाठयन्ति। कोरोना अणुसंक्रमणे काले छात्रेभ्यः नव्यानुभूतिं प्रदातुं विद्यालयेन इयं पद्धतेः प्रारम्भः अकरोत्। वर्णतीरं कलागोष्ठ्यो विद्यमान 62 छात्रकलाकाराः नूतनकल्पनायै रङ्गप्रवेशं कृतवन्तः। शिशुदिने अस्मिन् छात्राणां चाचाजी वर्यं चित्रलेखनद्वारा छात्रेभ्यः संस्थापनं कृत्वा भवति पद्धत्याः प्रारम्भः। कार्यक्रमे अस्मिन् छात्रेभ्यः अवष्टम्भः एवं सोत्साहं प्रदत्त्वा विद्यालयस्य चित्रलेख अध्यापकः लकेशः च अस्ति। कोळिकोड जनपदस्थ ललितकला कलाविहारे प्रवृत्ते चित्रप्रदर्शनं तथा वयनाड बाणासुर जलबन्धं पुरतः आयोजित चित्रलेखन शिबिरादि नैकाः कार्यक्रमाः छात्रेभ्यः अत्र सज्जीकृताः आसन्। वार्तादलं जनम्। अमेरिका राष्ट्रे एकस्मिन् दिवसे कोरोना अणुसंक्रमणेन रोगग्रस्तानां संख्या सार्ध 1 लक्षम् अधिगता। नवंबर मासस्य 4 दिनाङ्कात् पूर्वम् आदिन रोगग्रस्तानां संख्या 1 लक्षम् इत्यस्ति। एवं च सहस्राधिकानां जनानां मृत्युरपि प्रतिवेदयन्ति। पेन्सिल्वेनिया, इण्डियाना, मिन्नेसोटा आदिषु राज्येषु रोगग्रस्तानां संख्यायां वर्धना दृश्यते। UAE राष्ट्रे कोरोना अणुबाधया चिकित्सायां विद्यमान 5 जनाः मृताः अभवन् इति स्वास्थ्य प्रतिरक्षण मन्त्रालयेन सूचितम्।
राष्ट्रेऽस्मिन् एतावता 61,640,740 एकलक्षं जनेभ्यः रोगबाधा आवेदिता। एवं 28,500 जनाः एतावता मृत्युमुपगताश्च। गत 24 होराभ्यन्तरे काले UAE राष्ट्रे 5 जनाः मृतवन्तः इति स्वास्थ्यरक्षामन्त्रालयेन सूचितम्। चिकित्सायां विद्यमान 600 जनाः स्वस्थीभूताः अभवन्। समये नूतनया 200-1,000 जनेभ्यः अणुबाधा प्रतिवेदिता। अनेन आहत्य अणुबाधितानां संख्या 47,000 एकलक्षम् अधिगतम्। आहत्य मृत्युसंख्या तु 500 अधिगतम्। एतत्पर्यन्तं 7,400,000 कोरोना परिशोधना अकुर्वन् इति अधिकृतैः सूचितवन्तः। UAE राष्ट्रस्य निवासनानुज्ञापत्रं विद्यमानेभ्यः एकान्तवासं विना दुबाई एवं इतर उत्तरप्रविश्यासु गन्तुं शक्यते। अबुधाबी स्थाने निवसितेभ्यः सम्प्रति एकान्तवासम् अनिवार्यमेव। समयेऽस्मिन् इतर प्रविश्यायाः अबुधाबी स्थानं प्रति आगतेभ्यः नियन्त्रणानि अनुवर्तयिष्यन्ति। वार्तादलं जनम्। ഓസ്ട്രേലിയ രാഷ്ട്രേണ ആവിഷ്കൃത കൊറോണ പ്രതിരക്ഷണ ഔഷധം സുരക്ഷിതമിതി പരീക്ഷണഫലിതാംശः सूचयन्ति। क्वीन्स्लाण्ड् विश्वविद्यालयस्य तथा CSL लिमिटेड् संस्था च संयुज्य कोरोना प्रतिरक्षणौषधस्य निर्मितिम् अकरोत्। कोरोना विषाणुं विरुध्य आंटीबॉडी इत्यस्य आविष्कारः अकरोत् इति स्वास्थ्यमन्त्री ग्रेग् हण्टः अकथयत्। मण्डलकाल तीर्थचर्यायै शबरिमल श्री धर्मशास्तामन्दिरं श्वः सायं 5 वादने उद्घाटयिष्यति। तन्त्री कण्डरर राजीवरस्य साध्यक्षते मुख्यार्चकः AK सुधीर् नम्बूदिरिः मन्दिरोद्घाटनं कृत्वा दीपप्रोज्वलनं करिष्यति। संनियुक्त प्रधानार्चकः VK जयराज पोटिवर्यं माळिकपुरं मन्दिरस्य मुख्यार्चकं MN रजिकुमारं च मन्दिरस्य मुख्यार्चकत्वेन अभिषेकं करिष्यति। कोरोना अणुसंक्रमणम् अधिवर्धिते साहचर्ये वर्षेऽस्मिन् पन्दलं स्थाने तिरुवाभरणस्य दर्शनाय उद्घाटनं न करिष्यति इति पन्दलं नृपपरिवारजनैः सूचितम्। कोरोना प्रतिरक्षणौषधं प्रदातुं केरलराज्ये सर्वकार वैयक्तिक मेखलासु विद्यमान स्वास्थ्यप्रवर्तकानां सङ्केतस्वीकरणाय प्रक्रमः आरब्धम्। स्वास्थ्यप्रवर्तकेभ्यः आदौ प्रतिरक्षणौषधं प्रदेयमितितः भवति प्रक्रमः। ICMR प्राधिकरणस्य निर्देशमनुसृत्य प्रक्रमः आरब्धः। कोरोना विषाणोः टेस्ट पॉजिटिविटी अर्थे न्यूनता जायते इति विषयकं केरलराज्याय समाश्वासं प्रददाति। गतदिवसे 9.97% इति टेस्ट पॉजिटिविटी अर्हः अङ्कितः। कालेऽस्मिन् संशोधनायाः गणना कर्मदिवसे अपि न वर्धयति इति विषये विरोधः च वर्तते। गत 24 होराभ्यन्तरे 58,000 कोरोना परिशोधना प्रवृत्ता। कालेऽस्मिन् टेस्ट पॉजिटिविटी अर्हः 9.97% इति भवति। गत सप्ताहद्वयोः टेस्ट पॉजिटिविटी अर्हे परिदृष्टन्यूनता समाश्वासं प्रददाति। अक्टूबर मासे 18% इति आसीत् टेस्ट पॉजिटिविटी अर्हः। अधिकः प्रतिदिन कोरोना परिशोधना प्रवृत्ते दिने टेस्ट पॉजिटिविटी अर्हः 14% अधिकता आसीत्। परन्तु केरलमधुना गुरुतरस्थितिम् अधिगता इति सूचयन्ति स्वास्थ्यविदग्धाः। एवं च रोगविमुक्त्यर्थे अपि जायमान वर्धना अपि समाश्वासं प्रददाति। परिशोधनागणना संवर्धितुं विमुखता आचरति इति विषयोपरि विमर्शः अस्ति। स्वस्थीभूतेषु इतर स्वास्थ्यसमस्याः परिदृष्टविषयः आशङ्कां सृजति। दीपावली क्रिस्തുമസ് नववत्सरादिपर्वाणां भागतया अणुसंक्रमणं संवर्धिष्यति इत्यतः जाग्रता अवलम्बनीया इति स्वास्थ्यविभागेन पूर्वसूचना मतात्। वार्तादलं जनम्। केरलराज्यस्य प्रथम गोत्रवर्गपालिकायाम् इडमलकुडिस्थाने स्वास्थ्यविभागस्य अभावः दृश्यते। पालिकास्थानस्य आविष्करणात् 10 वर्षात् परमपि अत्र चिकित्सायै सुविधाः न विद्यन्ते। स्थाने अस्मिन् स्वास्थ्य उपकेन्द्रं तथा आयुर्वेद स्वास्थ्यकेन्द्रं च विद्यते। गुरुतर स्वास्थ्यसमस्याः विद्यमानाः कोटये तथा अडिमाली स्थाने द्वये वा गन्तव्याः भवन्ति। मार्गाणाम् अभावेन यात्रायै च क्लिष्टताम् अनुभवन्ति। मलङ्गर मार्तोमा ईसबीयसभायाः अध्यक्षत्वेन डॉक्टर गीवर्गीस् मार् थियोडोशियस् मेत्रोपोलितवर्यः पदारोहणं कृतवान्। तिरुवल्लास्थाने विद्यमानसभायाः आस्थाने पदारोहणकार्यक्रमः सम्प्रवृत्तः। दिवङ्गतस्य डॉक्टर जोसेफ् मार्तोमा मेत्रोपोलितवर्यः पदानुत्थितः भवति अयम्। वार्ता संस्कृतमत्र सम्पद्यते।